श्रूयते वा इदानीं मम वचनम्? आम् श्रूयते। भवत्याः वचनमपि स्पष्टं श्रूयते. सद्यः स्क्रीन् शेट् करोतु. होस्ट् डिसेबल्ड् पार्टिसिपेंट् स्क्रीन् शेरिंग्। क्षणं पश्यामि. इदानीं प्रयतताम्. समीचीनं, दृश्यते अधुना. भवती भवत्याः एक्स्प्लोरर् इति भवति खलु, फोल्डर् एक्स्प्लोरर्, सी ड्रैव् किमपि भवति, तदुद्घाटयितुं पश्यामः. अस्तु, समीचीनं, तत्र गच्छतु. स्पेस् कति अस्ति? तर्हि डि ड्रैव् इत्यस्मिन् स्थापयितुं वरमिति भाति. डि ड्रैव् इत्यत्र गच्छतु. समीचीनम्. अत्र एकं नूतनं फोल्डर् सृजतु, तस्य नाम गिट् इति भवतु अथवा गिट् हब् इति किञ्चित् भवतु. प्रविशतु, अन्तः प्रविशतु, रैट् क्लिक् करोतु, ओपन् इण्टर्नल् इति करोतु. ओपन् इण्टर्नल्, समीचीनम्. तर्हि अत्र पूर्वं तत्र जालपुटे दत्तान् आदेशान् चालयन्तु. दक्षिणपार्श्वे अन्ते वर्तते, अधः गच्छतु, अधः गच्छतु. गिट् क्लोन् इति आरभ्य कापि करोतु. गिट् क्लोन् इति पङ्क्तिं कापि कापि करोतु, तत्र पेस्ट् करोतु. न, तद् मास्तु, वस्तुतः तद् मास्तु, तद्व्यर्थं. द्वितीय अधः गच्छतु. गिट् क्लोन् सिङ्गल् ब्राञ्च् इति अस्ति. इतोपि अधः, इतोपि अधः. आं, तदेव तदेव, तत् कापि करोतु. पूर्णं वा? केवलम् एकां पङ्क्तिम्, एकैकशः एकां पङ्क्तिं कापि कृत्वा तत्र पेस्ट् करोतु. कापि करोतु, तत्र पेस्ट् करोतु. एण्टर्. सद्यः प्रतीक्षामहे. अस्तु, इदानीं किं करोतु, अग्रिम कमेण्ट् कापि कृत्वा पेस्ट् करोतु. जालपुटात् अग्रिमपङ्क्तिं गृहीत्वा पेस्ट् करोतु. अस्तु, अग्रिमपङ्क्तिं स्थापयतु. अस्तु, अग्रिमपङ्क्तिम्. अस्तु, समीचीनम्. इदानीम् आटम् इति उद्घाटयतु. पर्याप्तम्, आटम् इति उद्घाटयतु. किम् उद्घाटनीयम्? आटम् इति भवत्या स्थापितं, मया पूर्वमुक्तं.
आटम् इति तन्त्रं च सैव समीचीनम्। इदानीम् अत्र दृश्यमानं सर्वमपि पिदधातु नाम वेल्कम् गैड् इति अस्ति उपरि न तद् न तद् न तद् न अधः तत्र इण्टु आगतं पार्श्वे दक्षिणपार्श्वे तत् पिदधातु समीचीनम्। एतदपि पिदधातु पिदधातु। इदानीम् आड् फोल्डर्स् इति करोतु। अस्तु अधुना डि ड्रैव् इति अत्र गच्छतु। डि ड्रैव् गिट्हब् गिट्हब् उपरि तत् चिनोतु। तदनन्तरं सेलेक्ट् फोल्डर् इति करोतु। उपरि गच्छतु उपरि गच्छतु उपरि गच्छतु। मास्तु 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 इदानीं सेलेक्ट् सेलेक्ट् फोल्डर् इति करोतु। चिन्ता नास्ति चिन्ता नास्ति एवमेव भवतु। सेलेक्ट् फोल्डर् इति करोतु। अस्तु समीचीनम्। इदानीं भवती पश्यतु तत्र तैत्तिरियम् इत्यत्र गच्छतु। वामपार्श्वे तैत्तिरियम् इति दृश्यते। इदानीं सूत्रम् इत्यत्र गच्छतु। बौधायनः इत्यत्र गच्छतु। तदनन्तरं ब्रह्मकर्मसमुच्चयः इत्यत्र गच्छतु। पितृमेधकाण्डम् इत्यत्र गच्छतु। इदानीं जातव्यविषयः तत्र गच्छतु। जातव्यविषयः समीचीनम्। इदानीं पश्यतु एतत् सम्पादनीयम् अत्र एतावत् भवत्या यत्किञ्चित् कृतं तदत्र पेस्ट् करोतु। पश्यामः एतावत् किञ्चित् परिष्कृतं खलु तद् अत्र पेस्ट् करणीयम्। समीचीनं सम्पूर्णतया उपरि गच्छतु पश्यामः। अस्तु इदानीं सेव् करोतु कण्ट्रोल् एस्। समीचीनम्। इदानीं पश्यतु दक्षिणपार्श्वे अधः गिट् इति दर्शयति। गिट् हब् पार्श्वे अधः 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 सम्पूर्णतया अधः अधः गिट् इति दर्शयति। तत्र सूचीम् आनयतु। तत्र गिट् हब् पार्श्वे गिट् इति अस्ति। गिट् इति अत्र गच्छतु। समीचीनं नुदतु तत्र। अस्तु अत्र भवत्याः नाम लिखतु अपि च ईमेल् अड्रेस् लिखतु। अस्तु अत्र यूस् फार् आल् रिपासिटरीस् इति करोतु। यूस् फार् आल् रिपासिटरीस् समीचीनम्। इदानीं पश्यतु प्रतिवारं यदा कदापि भवती अत्र सञ्चिकां सम्पादयति तत्र कार्यस्य रक्षणं कण्ट्रोल् एस् इति उपयुज्य करोति भवती। तद् भवत्याः रक्षितं भवति। इदानीम् एतत् कथम् अन्तर्जाले प्रेषणीयं मां प्रति इति दर्शयामि। गिट् इति दक्षिणपार्श्वे भवती अधः गत्वा यथा इदानीं नुदितवती तादृशं नुदति। इदानीं किं कुर्मः अत्र सम्पूर्णतया आटं पिदधातु पुनः उद्घाटयतु। पश्यामः आटं सम्पूर्णतया पिदधातु पुनः उद्घाटयतु। समीचीनं। समीचीनम्। अवशिष्टम् एतत् वेल्कम् गैड् पिदधातु। तस्मात् पूर्वं डोण्ट् ओपन् अगेन् इति आसीत्। अग्रिमवारं न उद्घाटयिष्यत् भवतु चिन्ता नास्ति पिदधातु एतदपि पिदधातु। इदानीं स्टेज् आल् इति करोतु। इदानीम् अन्तर्जालं प्रति कथं प्रेषणीयम् इति भवती ज्ञास्यन्ति अस्ति जानाति। इदानीं स्टेज् आल् इति करोतु उपरि अस्ति उपरि दक्षिणपार्श्वे
हाँ स्टेज वाल इति करोतु। अस्तु इदानीं कमिट् मेसेज् इति किमपि उक्तं करोतु। प्रारम्भिकसम्पादनं यत्किञ्चित् भवति इच्छति, सन्देशं किमपि लिखतु कमिट् मेसेज् इत्यत्र। अधः अधः इतोपि अधः हा तत्र अस्तु कमिट् टु कण्टेण्ट् इति करोतु। हा अस्तु सद्यः इदानीं यत् किञ्चित् भवती कृतवती एतद् भवत्याः सङ्गणके एव रक्ष्यते। एतद् अन्तर्जालं प्रेषयितुम् अधः पुष् इति पुष् वन् इति आगतं सद्यः। अधः इतोपि अधः पुष किं कर्तव्य तद् पुष् इति यदा नुदति तदा यत्किञ्चित् भवत्या परिवर्तनं कृतं तद् अन्तर्जालं प्रति प्रेष्यते। एवम् गतम् इति इदानीं लागिन् करोतु, अपि च रिमेम्बर् इति करणीयं। तस्मात् पूर्वं भवत्याः गिट्हब् यूसर् नेम् यदस्ति तद् उक्तं करोतु। वस्तुगत्या अहं ईमेल् ऐ डि स्थापयितुम् अर्हामि वा? अहं न स्मरामि मम यूसर् ऐ डि किमस्ति. किं करोतु, भवती क्रोम् इत्यत्र गच्छतु सरलम्। अस्तु अधुना गिट्हब् अत्र उद्घाटितं, तत्र गच्छतु। ध्वनि समीरे उट्टङ्कितवती इति प्रतिभाति। इदानीं किं करोतु, भवती उपरि गच्छतु उपरि। तत्र दक्षिणपार्श्वे भवत्याः तत्र तत्र गच्छतु, समीचीनं, तत्र गच्छतु। अत्र सेट्टिङ्ग्स् इत्यत्र गच्छतु। अस्तु किञ्चित् अधः गच्छतु, उपरि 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 किञ्चित् तिष्ठतु। इतोपि उपरि किञ्चित्। अस्तु एस् एस् एच् एण्ड् जि पि जि कीस् इत्यत्र नुदतु। इदं वा तदेव अस्तु। अथवा एकनिमिषं किञ्चित् दृष्ट्वा वदामि। अस्तु किं करोतु, भवती डेवलपर् सेट्टिङ्ग्स् इत्यत्र नुदतु। अधः गत्वा डेवलपर् सेट्टिङ्ग् इति किमपि दृश्येत। समीचीनं, पर्सनल् एक्सेस् टोकन् इति नुदतु। फैन् ग्रे टोकन्स् क्लासिक् इत्यत्र गच्छतु। समीचीनम्, जनरेट् पर्सनल् एक्सेस् टोकन् इति नुदतु। गुह्यपदम् उट्टङ्क्य प्रविशतु। आटम् इति नुदतु, तदनन्तरम् एक्स्पिरेशन् नेवर् इति करोतु। कुत्र इति नोट् नोट् किमपि नुदतु, आटम् इति टैप् करोतु, नोट् इत्यस्मिन् आटम् इति टैप् करोतु। एक्स्पिरेशन् नेवर् इति करोतु, समीचीनं। तदनन्तरम् अधो गत्वा रिपो इति टिक् मार्क् स्थापयतु, रिपो इत्यत्र। समीचीनम्, अधः गच्छतु, इतोपि अधः, अधः अधः, जनरेट् टोकन् इति करोतु। अस्तु एतद् तत्र कापि करोतु, यदागतम् अधः अधः चतुष्कोणद्वयं दृश्येत अधः। तस्य उपरि नुदतु। तत्र समीचीनं, कापि करोतु। कापि कृतं वा? आम् पास्वर्ड् स्थाने तत् स्थापयतु। रिमेम्बर् इति करोतु, रिमेम्बर्, समीचीनं, सैन् इन् करोतु।
एतद् एरर् यदागतं तत् पिदधातु पुनः पुश् कर्तुं प्रेतताम् अतः पुनः प्रेतताम् हा समीचीनं सफलं जातम् इदानीं भवती ईमेल् मध्ये गच्छतु यत्किञ्चित् भवत्या कापि कृतं तत् तत्र रक्षतु भविष्ये कदाचित् उपयोगाय भवेत् GitHub Atom इति किञ्चित् लिखतु येन भविष्ये भवती स्मरिष्यति समीचीनम् इदानीं भवती GitHub उद्घाटितमस्ति खलु तत्र गच्छतु न Chrome इत्यस्मिन्नेव GitHub उद्घाटितं खलु तत्र गच्छतु हा GitHub वामपार्श्वे इतोपि वामपार्श्वे एतत् पिदधातु पिदधातु पर्सनल् एक्सेस् इति यदस्ति तत् पिदातुम् अर्हति आं समीचीनम् इदानीं भवती रिफ्रेश् करोतु समीचीनं वेदाः यजुः इति आगतं खलु तत्र गच्छतु आं तथैव अस्तु उपरि मास्टर् इति अस्ति खलु तत्र मास्टर् अधः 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 किं करोतु भवती तस्मात् पूर्वम् एतद् अनावश्यकशाखाः निष्कासयामः तदर्थं किं कुर्याम फैव् ब्राञ्चेस् इति अस्ति तत्र गच्छतु फैव् ब्राञ्चेस् मां दक्षिणपार्श्वे समीचीनं नुदतु अस्तु इदानीं पेच् वन् इति अस्ति खलु तद् निष्कासयतु पेच् वन् इति अधः दृश्यते तस्य अन्ते तस्याः पङ्क्तेः अन्ते अवकरपात्रमस्ति तस्य उपरि नुदतु आम् एवं इत्यपि निष्कासयतु समीचीनं स्टाटिक् फैल्स् इत्यपि निष्कासयतु समीचीनम् उपरि क्षणम् अस्तु समीचीनम् इदानीं कण्टेण्ट् इत्यस्मिन् गच्छतु तत् इदं वा अत्र विद्यमानम् समानं समानं द्वयमपि समानं गच्छतु प्रविशतु हा इदानीं पश्यतु यत्किञ्चित् भवत्या कृतं आटम् द्वारा यत्किञ्चित् सम्पादितं तदनन्तरं तत्र भवत्या सङ्गणके सेव् कृतं कमिट् कृतं तदनन्तरं पुष् इति कृतं पुष् इति कृतं चेत् अत्र आगत्य अवस्थितम् इदानीम् एतद् मह्यं प्रेषणीयं तदर्थम् अत्र आगत्य अस्मिन्नेव जालपुटे प्रतिवारम् आगत्य अतः जालक्षेत्रस्य स्थानं रक्षतु कुत्रचित् यतोहि भविष्ये अपि तद् भवत्याः उपयोगाय भवति साक्षात् अत्र आगन्तुं शक्नोति जालक्षेत्रस्य सङ्केतं रक्षतु उपरि हा तद् रक्षतु समीचीनम् इदानीं किं करोतु अत्र कान्ट्रिब्यूट् इति दृश्यते दक्षिणपार्श्वे किञ्चित् अधः अग्रिमपङ्क्तौ उपरि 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 सम्पूर्णतया अधः न आम् सिङ्क् फोर्क् इति दृश्यते तस्य वामपार्श्वे कान्ट्रिब्यूट् इति दृश्यते समीचीनं तस्य उपरि नोतु समीचीनम् ओपन् पुल् रिक्वेस्ट् इति करोतु प्रारम्भिकं सम्पादनम् अधः आगच्छतु सम्पूर्णतया अधः आगच्छतु क्रियेट् पुल् रिक्वेस्ट् इति करोतु तर्हि एषा प्रक्रिया
मह्यं भवत्याः सम्पादनानि प्रेषयितुम्। प्रारम्भे एतावत् क्लिष्टमासीत्, अग्रे गत्वा एवं न भविष्यति। अग्रे गत्वा केवलं भवती एटम् द्वारा सम्पादनं करिष्यति, तदनन्तरं तत्रैव स्टेज् चेञ्जस् अपि च कमिट् चेञ्जस् अपि च पुष् इति करोति, तदनन्तरम् अत्र आगत्य पुल् रिक्वेस्ट् इति प्रेषयति, तावदेव। एतद् अहं लभिष्ये। इदानीं फैल्स् चेञ्ज्ड् इत्यत्र गच्छतु, फैल्स् चेञ्ज्ड् उपरि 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 फैल्स् चेञ्ज् इत्यस्य उपरि वदतु। आं समीचीनम्। अत्र भवत्या किं परिवर्तितम् इति दर्शयति। अधुना बहु परिवर्तितम् इति प्रतिभाति, स्पेस् किमपि गतम्, अतः तावत् सूक्ष्मतया न दर्शयति, परन्तु साधारणतया एकैकम् अक्षरं यत्किञ्चित् भवत्या परिवर्तितं तद् अत्र सरलतया द्रष्टुं शक्यं भविष्यति। अस्तु, सद्यः एवं कथं परिवर्तनानि मह्यं प्रेषणीयानि इति दर्शितं। नूतनप्रक्रिया इत्यनेन न स्मरेत्, अतः प्रारम्भे पुनः भ्रमो भवति चेत् अवश्यं पृच्छतु, कापि समस्या नास्ति। सद्यः फुट् नोट् इत्यादिकं कथं करणीयम् इत्येवं दर्शयामि। भवती आटम् इत्यत्र गच्छतु, अथवा वाट्साप् वेब् अस्य रेकॉर्डिंग लब्धुं शक्नोमि वा? नाम पुनः पुनः प्रश्नापेक्षया यदि अस्तु, रेकार्डिङ्ग् भवति इति दृश्यते। हा आं, भवतु नाम रेकार्डिङ्ग् अपि प्रेषयिष्यामि। सद्यः वाट्साप् वेब् इत्यत्र गच्छतु, कश्चन सङ्केतः भवति प्रेषितः पूर्वम्। अस्तु, अधुना उपरि गच्छतु, उपरि उपरि, इतोपि उपरि, इतोपि, तिष्ठतु तिष्ठतु। इदानीं पश्यतु, उदाहरणार्थं शोधिता काचन सञ्चिका दृश्यते अत्र। प्रथमसङ्केतम् उद्घाटयतु। तद् दृष्ट्वा मया कृतं, परन्तु तत् तथा न जातम्। कथमिति वदामि, कथं करणीयमिति वदामि। पश्यतु, अथाचमनविधिः बोधायनीयशेषसूत्रे इति उद्धरणं किञ्चित् अधौ दर्शयन्ति। अथात् आचमनविधिं विधिं व्याख्यास्यामः इति, खलु? तद् उद्धरणां च तादृशपङ्क्तेः आदौ एतद् आम् एङ्गल् ब्राकेट् स्थापयामः, एङ्गल् ब्राकेट् तन्त्रं स्पेस् स्थापयामः। तस्य अर्थः एतद् उद्धरणं कस्माचित् ग्रन्थान्तरात् उद्धृतम् एतद् वाक्यम् इति ज्ञायते। स्पष्टं वा? एवम् उद्धरणानि एवं दृश्यते। अपि च पाराग्राफ् यद्भवति तस्य स्थाने स्पेस् द्वयम् आगच्छति। स्पष्टं वा? पाराग्राफ् भेदः कथं कल्पनीयः? स्पेस् द्वयं स्थापनीयम्। स्पेस् द्वयं स्थाप्यते चेत् पाराग्राफ् भवति। इदानीम् उदाहरणार्थम् अथाचमनविधिः बोधायनि शेषसूत्रे इति एकस्य पाराग्राफ् इत्यस्य समाप्तिः, तदनन्तरं इण्टर् द्वयं नुदितं, तदनन्तरं उद्धरण पाराग्राफ् आगतम्, अतः मध्ये इण्टर् द्वयम् अस्ति। एतावत् स्पष्टं वा? आमाम्। अस्तु, इदानीं पादटिप्पणी कथं योजनीया इति वदामि। पश्यतु, इदानीं तस्य अग्रे माषमग्नं तु किमपि तत्र लिखितमस्ति, तत्र अन्ते पादटिप्पणी क्यारेट् एकम् इति लिखितमस्ति। तस्य अर्थः अत्र पादटिप्पणी अत्र योजनीया इति तस्य अर्थः। तत्र कथं भवति इति चेत्, पादटिप्पणीसङ्केतः कुत्र भवति? पादटिप्पण्यां यद् डेफिनिशन् इति वदामः, फुट् नोट् डेफिनिशन् इति, तद् अग्रे लिख्यते। पादटिप्पण्याः उल्लेखः एवं तस्य पङ्क्तेः अन्तः क्रीणाति इति शब्दात् परं यद् दृश्यते तत् पादटिप्पण्याः उल्लेखः।
क्षणमेकं, यदि सा पादटिप्पणी नाम तस्य उल्लेखः, पादटिप्पण्याः उल्लेखः प्रथमम् इत्यत्र प्र इत्यस्य अनन्तरम् अस्ति चेत् तत्रैव लेख्यं वा अहोस्वित् लेख्यं वाक्यस्य? न तत्रैव यथा भवती अवगतवती तत् समीचीनं प्र इत्यस्मात् अनन्तरं पादटिप्पणी अस्ति चेत् तत्रैव लिखतु। हा, पुनश्च तस्मिन् PDF मध्ये पादटिप्पण्याः उल्लेखः कुत्र अस्ति इति मया नावगतम्, अस्तु क्षणं पश्य तदन्वेषणं तस्मिन्। पश्यं पश्यं क्षणं पुनः यत्र पादटिप्पण्याः उल्लेखः अस्ति तस्यैव अधः नाम तस्याः एव पङ्क्त्याः अधः पादटिप्पणी अपि लेखनीया वा? पादटिप्पण्याः सङ्केतादनन्तरं पादटिप्पणी कस्मिंश्चित् पाराग्राफ् मध्ये अस्ति तत् पाराग्राफ् यदा समाप्तेः अनन्तरं पादटिप्पण्याः कायः स्यात् पादटिप्पण्याः विवरणं स्यात् स्पष्टं वा। नाम सामान्यतः किं क्रियते, तस्य पृष्ठस्य अन्त्ये दीयते, नाम तत्रैव इतोपि समीचीनं समीचीनम् परिच्छेदद्वयम् अस्ति चेदपि पेज् पृष्ठं यद्भवति तस्य अन्त्ये भवति, अत्र पाराग्राफ् समाप्तेः अनन्तरमेव देयम् इति आशयः सत्यं वा? सत्यं पाराग्राफ् समाप्तेरनन्तरमेव पादटिप्पण्याः कायः स्यात्। पादटिप्पण्याः कायः कथं रचनीयः इति चेत् आदौ पादटिप्पण्याः या यः सङ्केतोऽस्ति तमेव सङ्केतं लिखित्वा तदनन्तरं कोलन् चिह्नं स्थापनीयम्। हा, मया तथैव कृतं, परन्तु तत्र किमपि अन्यदेव तद् नाम डिलीट् अपि कृत्वा प्रयत्नः कृतः, तथापि तत् सम्यक् न जातम्। सम्यक् अतः इति कथं भवती जानाति? यतः तत्र सम्यक् न दर्शयति, नाम इत्थं न दर्शयति अतः। हा, अस्तु अस्तु अस्तु। प्रायेण आटम् इदानीं दर्शयितुं पश्यामः आटम् एडिटर् उद्घाट्य एतावत् पादटिप्पणीं कामपि रचयित्वा तत्र उपरि दर्श्यते उपरि उपरि। हा, अत्र एवं चिह्नम् आगतम्, इदं न निर्गच्छति। विसर्गं नुदितवती न तु कोलन् चिह्नं स्थापनीयं तत्र कोलन् एव नुदितं मया। कोलन्। तर्हि भवत्या सङ्गणके यद् देवनागरी उट्टङ्कनप्रकल्पं निष्कास्य तदनन्तरं कोलन् नुदतु तदा कोलन् एव साक्षात् आगच्छेत् अधुना तु विसर्गः आगतः। पश्यतु इदानीं सम्यक् आगतम्। इदानीम् अत्र कश्चन दोषो अस्ति उपरि गच्छतु किञ्चित् अत्र के दोषाः दृश्यन्ते नाम आदौ उद्धरणानि न पृथक् लिखितानि एतद् यथा मया उक्तम् आङ्गल् ब्राकेट् हा, तथा न कृतम्। आम्, सर्वं करणीयं तथा करोतु स एकः दोषः। अपरस्तु दोषः यद् पादटिप्पणी एषा दृश्यते उपरि गच्छतु तस्य उल्लेखः कुत्र इति दर्शयतु तन्न लब्धं वा। न, तत् न लब्धं मया, कुत्र अस्ति इत्येव नावगतं, नाम ज़ूम् कृत्वा अपि दृष्टं, परन्तु सा संख्या न दृष्टा एव, नाम पादटिप्पण्याः उल्लेखः क्वापि न दृष्टः। अस्तु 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 मह्यमपि सद्यः न दृश्यते कुत्र स्यादिति मार्गान्तरेण अनुमेयं स्यात्। अस्तु तर्हि एतादृशसन्दिग्धस्थानेषु भवती किं करोतु पुनः एटम् इत्यत्र गच्छतु। अत्र पादटिप्पण्याः कायः अस्ति खलु तस्य अन्ते भवती लिखतु स्पेस् स्थापयतु तदनन्तरं स्क्वेर् ब्राकेट् द्वयं स्थापयतु अन्तः अपि इतोपि एकं स्क्वेर् ब्राकेट् स्थापयतु। समीचीनम् इदानीं सम्पादकटिप्पणी इति लिखतु। टिप्पणी इति लिखतु णी मास्तु णी णी नकारः। समीचीनं स्पेस् नुदित्वा डाश् स्थापयतु तदनन्तरं पुनः एकं स्पेस् स्थापयतु। अस्य उल्लेखः न लब्धः इति लिखतु पश्चात् अन्विष्यामि। एवं सन्दिग्धस्थानेषु भवती एवं लिखितुं शक्नोति न लब्धः दत्तः लब्धः न लब्धम् अस्तु। समीचीनम् इदानीम् एतद् पुनः एकवारं सेव् कृत्वा
इदानीं कथं प्रेषयति इति दर्शितुमहि. उदाहरणार्थम् आदौ स्टेज् आल् इति करणीयं, कमिट् सन्देशः स्थापनीयः, समीचीनं, कमिट् करोतु, पुश् करोतु. समीचीनम्. इदानीं पुनः तत्र क्रोम् इत्यस्मिन् गत्वा पश्यतु, पश्यामः. इदानीम् आकर्षणाभ्यर्थनं पूर्वमेव उद्घाटितं भवत्या सकाशात्. अत्र ओ रन्निङ्ग् औट् आफ़् टैम् इति दर्शयति. मीटिङ्ग् विल् एण्ड् इन् 10 मिनिट्स्. अस्तु, इड्डु नुदतु. अस्तु, भवतु. इदानीम् अत्र कमिट्स् टु इति आगतं, पश्यतु तत्र वामपार्श्वे. आम्, तत्र गच्छतु. समीचीनम्. इदानीं पश्यतु, पुनः प्रयत्नः इति दृश्यते. 39 सेकेण्ड्स् अगो, स्पष्टं खलु? तद् भवत्या सङ्गणके यत् किञ्चित् कृतं तद् अन्तर्जाले आगतं, मह्यं प्राप्तम् इति ज्ञायते. आकर्षणाभ्यर्थनं पूर्वमेव एकम् उद्घाटितं चेत्, आकर्षणाभ्यर्थं नाम पुल् रिक्वेस्ट्, तर्हि नूतनं न उद्घाटितुं शक्यते, न च उद्घाटनस्य अपेक्षा वर्तते. अहं साक्षात् लभ्यते. यदि अहं भवत्याः आकर्षणाभ्यर्थनं स्वीकृत्य पिदधामि, तर्हि पुनः परिवर्तनानि प्रेषयितुं पूर्वं दर्शितरीत्या पुनः आकर्षणाभ्यर्थनम् इत्युक्ते पुल् रिक्वेस्ट् उद्घाटनीयं भवेत्. सद्यः इदानीं दक्षिणपार्श्वे 8BC इति किमपि दर्शयति, दक्षिणपार्श्वे, अधः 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 सर्वस्मात् अधः. तत्रैव तत्रैव दक्षिण दक्षिणं पार्श्वे, दक्षिणपार्श्वे, इतोपि उपरि पुनः प्रयत्नः. तस्य उपरि नुदतु, पश्यतु, अधः गच्छतु. पश्यतु, भवत्या किं परिवर्तनं कृतम् इति एवं स्पष्टं दर्शयति. एवम् अहं भवत्या किं परिवर्तितम् इति दृष्ट्वा केचन दोषाः सन्ति चेत् सूचयितुं शक्नोमि, अथवा स्वीकृत्य संयोजयितुं शक्नोमि मम कृतौ. सद्यः भवती कथं करणीयम् इति अवगतवती इति मन्ये. फुट् नोट् कथं स्थापनीयम्, अपि च किं उल्लेखाः कथं करणीयाः इति ज्ञातवती. अन्तिमः एकः विचारः अस्ति, तत्र उदाहरणार्थम् एकं पृष्ठम् उद्घाटितं खलु, सम्पादित सञ्चिका काचन दर्शिता दक्षिणपार्श्वे उपरि. आम्, तत्र गच्छतु. तत्र पश्यतु, पेराग्राफ़् भेदः कथं करणीयः इति उक्तं भवत्यै. इदानीम् एकस्मिन्नेव पेराग्राफ् मध्ये पङ्क्तिद्वयं स्यात् चेत् तर्हि कथं भेदः कल्पनीयः इति पश्यामः. तत्र दन्तवद्दन्तसक्तेषु दन्तवत्तेषु इति धारणा इति दृश्यते खलु. आम्, तस्य पङ्क्तेः अधः सेलेक्ट् करोतु, तत् धारणा इति सेलेक्ट् करोतु, पूर्णपङ्क्ति. पश्यतु, अन्ते स्पेस् द्वयम् अस्ति, अवगतं वा? अन्ते स्पेस् द्वयं दृश्यते. अतः एकस्मिन्नेव पेराग्राफ् मध्ये, उदाहरणार्थं श्लोकार्धस्य श्लोकार्ध अग्रिमश्लोकार्धात् पूर्वम् एवं स्पेस् द्वयं स्थापयित्वा एण्टर् नुदनीयम्. एकस्मिन्नेव पेराग्राफ् मध्ये स्पेस् कल्पयितुं, स्पष्टं वा? पेराग्राफ् भेदं कल्पयितुम् एण्टर् द्वयम्, एकस्मिन्नेव पेराग्राफ् मध्ये पङ्क्तिभेदं कल्पयितुं स्पेस् द्वयं कृत्वा एण्टर् करणीयम्. एतावदेव तन्त्रम्, अन्यत् किमपि न विशिष्टमस्ति. अन्ततो गत्वा किं भवति, दर्शयामि क्षणम्. अस्तु, सद्यः वाट्सप् द्वारा एकः सङ्केतः प्रेषितः, तद् उद्घाटयतु. सम्पूर्णतया तद् उद्घाटयतु. अन्ततो गत्वा यत्किञ्चित् भवती करोति. इदानीम् उदाहरणसञ्चिकां भवती दृष्टवती, अन्ततो गत्वा जालक्षेत्रे एवं दर्शयति पादटिप्पण्यादिकम्. अधः गच्छतु. इदानीं पश्यतु, अत्र पङ्क्तिभेदं दृश्यते, पङ्क्तिभेदं द्रष्टुं शक्नोति, अपि च पेराग्राफ् भेदं द्रष्टुं शक्नोति. यत्र एण्टर् द्वयम् अस्ति तत्र पेराग्राफ् भेदः कल्पितः. यत्र पङ्क्तिभेदः अस्ति उपरि गच्छतु, किमपि श्लोकं पश्यतु.
तत्र पङ्क्तिभेदः दृश्यते, उल्लेखः पृथक् दृश्यते, वामपार्श्वे एका रेखा दृश्यते, तस्य अर्थः उल्लेखः एषः इति। अपि च प्रयोगः इति दृश्यते खलु, प्रयोगः आम्, तद् हेडिङ्ग् इति, तद् कथं लिखितम् इति पश्यतु भवती, पुनः मूलं गत्वा दक्षिण उपरि दक्षिणपार्श्वे आम्, तत्र अधः गच्छतु, प्रयोगः इति कथं लिखितमिति पश्यतु, आम्, हाश् हाश् स्पेस्, तादृशं सेक्षन् भेदः, सेक्षन् हेडिङ्ग् एवं लेखनीयम्। एतावत् स्पष्टं खलु? हा अस्तु। अपि च अन्ततो गत्वा इतोपि एकः विचारः, यत्र सस्वरपाठस्य उल्लेखो वर्तते, वेदमन्त्राणाम् उल्लेखो वर्तते, यत्र स्वराः सन्ति, तत्र परिष्कारस्य श्रमं न करोतु, तत्र केवलं वेदमन्त्रादिः इति प्रारम्भे लिखतु, तद् वाट्सप् द्वारा प्रेषयामि, अन्ते वेदमन्त्रान् वेदमन्त्रावसानम् इति किमपि लिखतु, येन पश्चात् अहं कुतश्चित् कापि कृत्वा स्थापयामि, यतोहि भवत्याः परिष्कारः श्रमपूर्णः भवेत्। एतावत् करोतु, तावदेव। अग्रे एतद् वेदमन्त्राः यत्र आगच्छन्ति तत्र किं करणीयमिति दर्शयिष्यामि। एतत् चित्रं यावत् कथं रक्षितम् इति न जानामि, यावत् रक्षितं तद् कुत्रचित् अन्तर्जाले उपारोप्य भवती प्रेषयिष्यामि, अस्तु वा? सन्देहाः सन्ति चेत् पृच्छतु, वाट्सप् द्वारा प्रश्नं शक्नोति, टेलिग्राम् मध्ये नास्ति इति मन्ये भवति, अस्मि अहम्। ओ टेलिग्राम् मध्ये पृच्छति वा, तदेव वरं भवति, तत्रैव पृच्छतु, तत्रैव उत्तरं प्रेषयिष्यामि। अस्तु, आम्, नमस्कारः। धन्यवादः।